अथ शुक्लयजुर्वेदीय रुद्राष्टाध्यायी अथ प्रथमोऽध्यायः श्री गणेशाय नमः। हरिः ॐ मा गणानां त्वा गणपतिगुं भवामहे, प्रियाणां त्वा प्रियपतिगुं भवामहे, निधीनां त्वा निधिपतिगुं भवामहे। वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम्मा, गायत्री दृष्टुप जगति अनुष्टुप पंक्त्या सह बृहत् श्रिया ककुप्सूचीभिः सम्यन्त्वा द्विपदा चाशुपदा स्त्रिपदा चषट्पदाः विच्छन्दा चषच्छन्दाः शुचिभिः सम्यन्त्वा सहस्तोमाः सहछन्दस आवृतः स प्रमारिकयः शतदैव्याः पूर्वे कम्पन्ता मनुदृश्य धीरा अन्वाले विरे रथ्यो नरस्मिन्न जज्जाग्रतो दूरमुदैति दैवन्तदुसुतस्य तथैवैति दूरङ्गमञ्ज्योतिकाञ्ज्योतिरेकम् तन्मे मनः शिवसङ्कल्पमस्तु। येन कर्माण्यपशोमनीखिणो जगे क्रीडवन्ति विदधे कुधीराः यत्पूर्वम् यक्षमन्तः प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु। यत्प्रजानमुत चेतो ज्योतिरन्तरमृतम् प्रजासु मान्तरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु। येनेदम् भूतम् भुवनम् भविक परिगृहीतममृतेन सर्वम् मा येन चिकित्सायते सतहूता तन्मे मनः शिवसङ्कल्पमस्तु। यस्मिन् ऋचः सामयजोगुङ्गि यस्मिन् प्रतिष्ठिता रतनाभाविवाराः यस्मिन् चित्तं गर्वमोदं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। सुखारतिर्स्वानिव जन्मनुख्याने नीयते भीषुभिर्वाजिन इव हृत्प्रतिष्ठञ्जदचिरञ्जविष्ठन् तन्मे मनः शिवसङ्कल्पमस्तु। अथ द्वितीयोऽध्यायः। हरिः ॐ मा सहस्रशिरेखा पुरुषः सहस्राक्षः सहस्रपाथ स भूमिगुं सर्वत्सृत्वात्यधिशतदाङ्गुलम् मा पुरुक एवेदगुं सर्वं यद्भूतं यच्च भाव्यं मा हुतामृतत्वसि सानो यदन्येनातिरोहति एतावानस्य महिमातो जायाश्च पुरुकः पादोश्च विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्धौ दैत्पुरुकः पादोऽस्येहा भवत्पुनः ततो विश्वं विक्रामशासनानसने अभि ततो विराटजायत विराजो अभिपूरुकः स जातो अत्यरिक्षतपश्चाद्भूमिमतो पुरः तस्माद्या सर्वहुतः संवृतं मृगदाज्यं मा पशुस्तासुकरे वायव्यानारण्य ग्राम्याश्चि तस्माद्या सर्वहुतरिचः सामारिजिगिरे छन्दांसिजिगिरे तस्माद्यजायत तस्माद् स्वा अजायन्त जिकेचो भयादतः गावो हरिगिरे तस्माद्ध्याता अजावयः तं जयम्बरहि प्रोक्षन् पुरुकं जातमकृतः तेन देवायजन्त साध्यारिकयसजे यत्पुरुकं व्यददुः कथिताभ्य कल्पयन्न मुखं किमस्यासीत् किं बाहु किमुरुपादा उच्येते ब्राह्मणोश्च मुखमासीत् बाहुराजन्यः पितः ऊरु तदस्य वैश्यः पद्भ्यां सूत्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुष प्राणश्च मुखादग्निरजायत नाभ्याःसीदन्तरिक्षपुंसीर्ष्णोद्योः समवर्तत पद्भ्यां भूमिदितः श्रोत्रा तथा लोकान् अकल्पयन्न यत्पुरुकेण हविका देवाद्यमगन्पत वसन्तोऽस्यासीदाज्यं ग्रीकमध्यमः शरद्धभिः सप्तास्यासन् परिधस्त्रिः सप्तसमिदः पिताः देवादधिजन्तनुमाना अवदृन् गुरुकम् वसुम् यज्ञेन जिगमयजन्त देवास्तानि धर्माणि प्रथमान्यान्नातेहनाकम् महिमानः सचन्दरित्रपूर्वे साध्याः यज्ञेन जिगमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न तेहनाकम् महिमानः सचन्दरित्रपूर्वे साध्याः सन्ति देवाः अभ्यः संवृतः पृथिवीरसाच्य विश्वकर्मणः समवर्तताग्रे तस्य तुष्टाविगतरूपमेति तन्वर्तस देव त्वमाजानमग्रे वेदाहमेतम् गुरुकम् महान्तमादित्यवर्णन्तमसः परस्तात्
तमेव विदित्वादि मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापति शरति गर्भे अन्तर्याय मानो बहुधा विजायते तस्य योनिं परिवसन्ति धीरा तस्मिन् हतस्तु भुवनानि विश्वा जो देवेभ्य आदपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मये रुचं ब्राह्मण्यनयन्तो देवाग्रे तत् ब्रुवन्न यस्वैवं ब्राह्मणो विद्यात् स देवासन्वसे श्रीशते लक्ष्मीशपुण्यावहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यातं कृष्णन्निखाणां मैखाणा सर्वलोकं मैखाणा। अथ तृतीयोऽध्यायः। हरिः ॐ मा आसुः शिशानो ऋषभो न भीमो घनाघनः चोरशरकणीनां मा सङ्क्रन्दनो निमिक एकवीरः तदपुंसेन अरयसाकमिन्द्रः सङ्क्रन्दनेन निमिकेण धृणा चित्कारेण श्रवणेन धृणा तदिन्द्रेण जयतसद्वञ्चुतो नर इगुवसेन कृष्णा स इगुवतैः सनिकङ्गिविवसे सङ्कृष्टता सयुत इन्द्रो गणेन सगुंसृजति सोमपापाहुसति व्रधन्वा प्रतिहिता वीरस्ता बृहस्पते परिदीयारते नक्षोभामित्रा अपबाधमानः प्रभञ्जन् सेनाः प्रविणो युधा जयन्न समाकमेध्य पिता रथानां बलविजयाय सवीरः प्रवीरः सात्मान्वाजी सामानग्रह अभिवीरो अभिरुद्वासहोजा जैत्रमिन्द्ररथमातिष्ठ गोविद गोतविदं गोविदं वज्रबाहुञ्जयन्तमजम प्रविणन्तमोजस इमपुंस जाता अनुवीरयत्वमिन्द्रपुंसकार्यो अनुसगुंरभम् अभिगोत्राणि सहसा गाहमानो दयो वीरः सतमन्यवृन्द्रः दुश्यवनः पृतनाघाटयुद्योऽस्माकपुंसेन अवतु प्रयत्सु इन्द्र आदानेता बृहर्पतिर्दक्षिणाद्यः पुरहेतु सोमः देवसेना नाम विभञ्जते नाञ्जयन्ते नाम मरुतो जन्तु ब्रह्म इन्द्रस्य विष्णौ वरुणस्य राज्ञा आदित्यानां मरुता कृतौ ब्रह्म महामनसां भुवनच्यवानां गोघो देवानाञ्जयतामुदस्थात् उद्धरिकयमघवन्नायुधानि चतुरां मामकानां मनागुंसि उद्वृत्रहन्वाजिनां वाजिनानि त्रधानां जयताञ्जन्तु घोघाः अस्माकमिन्द्रः समृते कृत्वजेतस्माकञ्जायिकवस्था जयन्तु अस्माकं वीरा उत्तरे भवन्तु स्मा उदेव अवताः वेघु अमीखाञ्चितं प्रति लोभयन्ति गृहाणाङ्गान्यपे परेहि अभिप्रेहि नृताः सुसोकैरन्धेनामिन्द्रास्तमसा सचन्ताम् अवशापरापद सर्वे ब्रह्मसघुंसिते गच्छामित्रान् प्रपद्य स्वमामीकान् कञ्चनोच्छिकः प्रेरा जयता नर इन्द्रो वः सर्वजक्षतु उग्रावः सन्तु वाहवो नादृग्याजता सथ असौ जाहेना मरुतः परे कामभेदिनहोजसा स्मृतमाना ताङ्गूहत तमसापकृते न जतामि अन्यो अन्यन्न जानन्न यत्र बाणाः संवदन्ति कुमारा विशिका इव तन्न इन्द्रो बृहस्पतिरदितिः सर्वजक्षतु विश्वाहा सर्वजक्षतु मर्माणि देवमणाच्छादयामि सोमस्त्वा राजा मृतेनानुमस्ताम् पुरोर्वरीयवरुणस्ते कृणोतु जयन्तं त्वानुदेवा वदन्तु। अथ चतुर्थोऽध्यायः। हरिः ॐ मा विभ्राट् बृहद्देवतु सौम्यं मध्वायुर्दधज्ञपदा बहिरुतं वातजूतोजो अविरचति मनः प्रजाः उपोकपुरुधा विराजति उदयञ्जातवेदसं देवं वहन्ति केतवः दृशे विश्वाय सूर्यं मा येनापावकचक्षसा पुरण्यन्तं जना अनु त्वं वरुण पश्यसि दैव्यावद्वर्यो आगतगुणथेन सूर्यत्वचा मध्वाद्यगुङ्गमञ्जाते तं पृणथायं वेन चित्रं देवानां मा तं पृणथा पूर्वथा विश्वतेमथा ज्येष्ठता तिम्बरैकतगुङ्गर्विदं मा प्रतीचीनं व्रजनन्दो हसे ध्वनिमा सुञ्जयन्तमनुयासु वर्धसे अयं वेन शोधयत्कृषिगर्भा ज्योतिर्जरायुरजसोऽभिमाने इममवाग्सङ्गमे सूर्यस्य शिशुन्न विप्रापतिभिरिहन्ति चित्रं देवानामुदगादने कञ्चक्षुर्मित्रश वरुणस्याग्नेः आप्राद्य वा पृथिवी अन्तरिक्षं सूर्य आत्मा जगतस्तु सुखश आन इडाविर्विदते सुस्वस्ति विश्वानरः सविता देव एतु
अभिजधा जुवानो मत्तदानो विश्वंजगदा विवित्वे मनीखा जतद्यक्च्य पुत्र अन्नुदगा अभिसूर्य सर्वंत दिंद्र देवसे तारणिर विश्वदर्शतो ज्योतिक्रदति सूर्य विश्वमाभाति रोचनम्मा तत्सूर्यस्य देवत्वं तन्महित्वं मध्याकर्तोर्वितदकुं संजभार जदेदैत्त हरितः सदस्थादात्रात्रि वासस्तन्ते सिमस्मै तन्मित्रसवर्णस्या विचक्षे सूजोरूपं गृणितेद्योरुपस्थे अनन्तमन्यदृशदस्य भाजः कृष्णमन्यधरितः संभरन्ति महा असि सूर्यबलादित्य महा असि वास्ते ततो महिमा परस्यते दादेव महा असि वसुजस्रवता महा असि सदरादेव महा असि मन्ना देवानाम सृजः पुरोहितो विभुज्योतिरदाभ्यं मा श्रायन्तैव सूर्यं विश्वे दिन्द्रशवक्षत वसूनि जाते जनमान ओजसा प्रतिभागन्नदीधिमा अद्या देवा उदिता सूर्यस्य निरगुंहसः पिकृता निरवद्यात् तन्नो मित्रो वर्णो मा महन्तामदितिः सिन्धुः पृथिवी उद्योः आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मध्यञ्च हिरण्ययेन सविता रथेन देवो जाति भुवनानि पश्यन्न अथ पञ्चमोऽध्यायः हरिः ओम् नमस्ते रुद्रमन्यभूतो दैवे नमः बाहुभ्यामुदरे नमः जाते रुद्रशिवा तनुरघोरा पापकाशिनी तया न तन्वा सन्तमया गिरिसन्ताभिजाकशीः यामिघुं गिरिसन्तहस्ते विवक्षसवे शिवाङ्गिरिद्रतां कुरुमाहि पुंसीः पुरुखं जगत शिवेन वचसा त्वागिरिसाक्षावदामसि यथा नः सर्वमिच्छगदैष्मकुं सुमना असत अध्यवोचदधिवक्ता प्रथमो देव्योऽभिगग अहिश्च सर्वाञ्जं भयं सर्वाश्च जातु धान्यो धराचीः परासुव असौजताम्रो अरुण उदबभ्रुः सुमङ्गलः ये चैन गुंरुद्रा हवितो दिक्षुश्रिताः सहस्रसो वैका गुहेण धीमहे असौजो भद्रवदिनीलग्रीवो विलोहितः उदैनं गोपा अतिसन्नतिसन्नुदहार्यः सदृष्टो मृडयादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीटुभे अथो जेतसि सर्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनसोमवयोराज्ञोर्याम्बा शाश्वते हतैकवः पराता भगवोपव विद्यं धनुः कपतिनो विशल्यो बाणवा उत अनेतन्नशजायिकव आहुरशनिकङ्गधिः जाते हेतिर्मे दृष्टमहते बभूवते धनुः तया स्मान् विश्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरसा नृणतु विश्वतः अथो जयिकुदितवारे कस्मन्निधेहि तम् अवतत्य धनुष्टभुं सहस्राक्षसते खुधे निशीर्ज कल्याणामुखा शिवो नः सुमना भव नमस आयुधाय नाजताय तृष्णवे उहाभ्यामुदते नमो बाहुभ्यां तव धन्वने मानो महान्तमुदमानो लघ्रह्मानक्षन्तमुदमानक्षिलं मा मानो वधीः पितरं मोद मातरं मानः प्रियास्तन्वो रुद्ररीरिखः मानसो केतनये मान आयुधि मानो गोकुमानो अभेपुरीरिखः मानो वीरानुरभामिनौपधिर्हविकान्तः सदमित्वाहवामहे नमो हिरण्यबाहवे सेनान्ये दिशाञ्जपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः शकिञ्जराय तुकीमते पथीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो पवलुताय व्याधिने नानां पतये नमो नमो भवतेत्यै जगदां पतये नमो नमो रुद्राय दत्तायिने क्षेत्राणां पतये नमो नमः सूताय हन्त्यैवनानां पतये नमो नमो रोहिताय सपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिवृतिनायौकदीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नम उच्चैर्घोखाय ग्रन्थयते पतीनां पतये नमो नमः कृष्णाय दया धावते तत्त्वनां पतये नमो नमः सहमानाय दिव्यादिन आव्याधिनीनां पतये नमो
namo nikangire kakubhaya sena nam padaye namo namo nijerave paricharaya rilya nam padaye namo namo vanchate parivanchate sthayu nam padaye namo namo nikangira ikudimate tukara nam padaye namo namaha nikai vyojika kusbyo mishra nam padaye namo namo nimabhyo nakanjara dhoi krinta nam padaye namaha Nama Ushri Gire Giri Charaya Kulyuncha Nam Padaye Namo Nama Ikumadhyo Tanvayi Vishavo Namo Nama Atanvane Vyaha Pratitadhane Vishavo Namo Nama Ayachadhyo Sadhishavo Namo Namo Vishyadhyo Vidyat Vishavo Namo Namaha Sopadhyo Jagat Vishavo Namo Namaha Sayane Vyaha Sine Vishavo Namo Nama Sishadhyo Dhavat Vishavo Namo Namah sabhabhyah sabhapati vishavo namo namo svibhyo sabhapati vishavo namo nama abhyadhinibhyo vidyanti vishavo namo nama uravistrikumhari vishavo namo namo ganebhyo ganapati vishavo namo namo vratebhyo vratapati vishavo namo namo krutebhyo krutapati vishavo namo namo virupebhyo visvarupe vishavo namo Namaha Senabhyaha Senani Vishavo Namo Namo Ratibhyo Arate Vishavo Namo Namaha Shatribhyaha Sangrihiti Vishavo Namo Namo Mahabhyo Arvake Vishavo Namaha Namastakshabhyo Ratakare Vishavo Namo Namaha Kulalebhyaha Garmare Vishavo Namo Namo Nikarebhyaha Punyashe Vishavo Namo Namaha Swaribhyo Mrigai Vishavo Namo Namaha Sabhyaha Swapati Vishavo Namo Namo Bhavaya Chardraya Cha Namaha Sarvaya Cha Pashupataya Cha Namo Nilakrivaya Cha Siddhikandaya Cha Namaha Kapardine Cha Vrtaketaya Cha Namaha Sahasrakshaya Cha Satadhanvane Cha Namo Girishayaya Cha Sipishtaya Cha Namo Medushtamaya Cha Bhumate Cha Namo Vishvaya Cha Vamanaya Cha Namo Brihate Cha Vargiyase Cha Namo Vridhaya Cha Savardhe Cha Namo Gyaya Cha Pratamaya Cha Namaha Save Cha Adhiraya Cha Namaha Sikraya Cha Sibhyaya Cha Namo Urmyaya Cha Vusanyaya Cha Namo Nadeyaya Cha Dipyaya Cha Namo Jeshtaya Cha Kanishtaya Cha Namaha Purvajaya Cha Parajaya Cha Namo Madhyamaya Cha Pagalbhaya Cha Namo Jaganyaya Cha Udunyaya Cha Namaha Sobhyaya Cha Pitasaraya Cha Namo Jamyaya Cha Chepmyaya Cha Namaha Shokyaya Cha Vasanyaya Cha Namo Urvajaya Cha Kalyaya Cha Namo Vanyaya Cha Kachyaya Cha Namaha Sravaya Cha Pratisravaya Cha Namaha Sugenaya Cha Surataya Cha Namaha Suraya Cha Vabhedine Cha Namo Bilvine Cha Kavachine Cha Namo Varmine Cha Varudine Cha Namaha Sutaya Cha Sutasenaya Cha Namo Dundubhyaya Cha Hananyaya Cha Namo Dushnave Cha Pramishaya Cha Namo Nikangine Cha Kudimate Cha Namasti Kshne Kave Cha Yudhine Cha Namaha Swayudhaya Cha Sudhanvane Cha Namaha Sutyaya Cha Patyaya Cha Namaha Katyaya Cha Nipyaya Cha Namaha Kulyaya Cha Rasyaya Cha Namo Nadeyaya Cha Vaisantaya Cha Namaha Kupyaya Cha Vadyaya Cha Namo Vidyaya Cha Tapyaya Cha Namo Medhyaya Cha Vidyaya Cha Namo Vargyaya Cha Vrgaya Cha Namo Vatyaya Cha Rekmyaya Cha Namo Vastupyaya Cha Vastupaya Cha Namaha Somaya Cha Rudraya Cha Namastamraya Cha Arunaya Cha Namaha Sangave Cha Pasupataye Cha Nama Uraya Cha Bhimaya Cha Namo Krevataya Cha Durevataya Cha Namo Antre Cha Haniyase Cha Namo Vrishyebhyo Harikesebhyo Namastaraya Namaha Sambhavaya Cha Mayobhavaya Cha Namaha Sangaraya Cha Mayasaraya Cha Namaha Sivaya Cha Sivadaraya Cha Namaha Padyaya Cha Vajaya Cha Namaha Pratarnaya Chottarnaya Cha Namastirthyaya Cha Kulyaya Cha Namaha Supyaya Cha Venyaya Cha
नमः जगत्याय च प्रवाहजाय च नमः किंशिलाय च क्षयणाय च नमः कमलिने च कुलसये च नमः किरीट्याय च प्रपत्याय च नमो मृगाय च गोष्ठ्याय च नमस्तल्प्याय च गेहजाय च नमो हृदयाय च निवेद्याय च नमः काट्याय च गवरेष्ठाय च नमः सुव्याय च हर्याय च नमः पाकुसव्याय च रथस्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्व्याय च नमः पर्णाय च पर्णसदाय च नमः उद्गुरुमाणाय च विघ्नते च नमः आकिदते च प्रतिदते च नमः इकुकृतो धनुकृते च नमो नमो वहाकिलिकेभ्यो देवानागुणेभ्यो नमो विचिलकेभ्यो नमो विखिलकेभ्यो नमः आनिहतेभ्यः द्रापे अन्धसुपते दरिद्रनीलरोहिता आसां प्रजानां मेकां वसूनां मा भेर्मारो मोचनः किञ्चना ममत इमार्द्राय तवसे कपतिनेक्षय द्वीराय प्रवरामहे मतिः यथा समर्थतिपदे जतिपदे विश्वं सङ्ग्रामे अभिन्नरातुरं वा जातेन्द्र शिवा तनुः शिवा विश्वाहा भेखजि शिवार्द्रस्य मेघजि दयानो मृडजीवसे परिणो रुद्रस्य हे त्रिविणति परिपेखसि दुर्मतिरथायोः अवस्थिराम भवभ्य तनुपमीभ्रतो कायतनयाय मृड मेरुषम शिव तम शिवो नः सुमना भव परमे वृष आयुधन् निधाय कृतिम् वदान आचल पिनाकम् विभ्रदागहि विकृतमिलो हि नमस्ते अस्तु भगवः जाते सात्र गुहे तयोन्यवसन्निवपन्तु ताः सहस्राणि सहस्रतो बाहरो सवहेतयः तासामीशानो भगवः पराचीना मुखाग्रहि असङ्ख्याता सहस्राणि जेर्द्रा अधिभूम्याम् एकाङ्गालयोजने वधन्वानि तन्मसि अस्मिन् मात्रणवेन्तरिक्षे भवानि एकाङ्गालयोजने वधन्वानि तन्मसि नीलग्रीवाः श्रीकण्ठादिव गुणद्रा उपस्थिताः एकाङ्गालयोजने वधन्वानि तन्मसि नीलग्रीवाः श्रीकण्ठाः सर्वाहदा क्षमाचराः एकाङ्गालयोजने वधन्वानि तन्मसि जयवृक्षे कृतपिञ्जरा नीलग्रीवा विलोहिताः एकाङ्गालयोजने वधन्वानि तन्मसि ये भूतानामधिपतयो विशिखासः कपतिनः एकाङ्गालयोजने वधन्वानि तन्मसि ये पदाम्पतिरक्षयनैलविता आयुधाः एकाङ्गालयोजने वधन्वानि तन्मसि ये दीर्घानि प्रचलन्ति शिखासानि गङ्गिनः एकाङ्गालयोजने वधन्वानि तन्मसि येन्ये सुविधयन्ति मात्रोजनान्न एकाङ्गालयोजने वधन्वानि तन्मसि जयितावन्तश भूया कुंसरिशोरुद्रावितस्थिरे एकाङ्गालयोजने वधन्वानि तन्मसि नमोऽस्तुभ्यो जय दिविकामलकनिभवः तेभ्यो दशप्राचीर्दशदक्षिणा दश प्रतिदशो दीर्दशो द्वाः तेभ्यो नमो वसुजेन बन्धुजेन मृडेन्दुदेशमेकाञ्जम्भेदमः नमोऽस्तु तेभ्यो जयन्तरिषेकां वादनिभवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतिदशो दीर्दशो द्वाः तेभ्यो नमो वसुजेन बन्धुजेन मृडेन्दुदेशमेकाञ्जम्भेदमः नमोऽस्तुभ्यो जय पृथिव्यादेकामण्डलिभवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतिचीर्दशो दीचीर्दशो द्वाः तेभ्यो नमोऽस्तु तेन बन्धुतेन मृळयन्तु तेजन्तिमोचितमेकाञ्जम्भेदमः अथ षष्ठोऽध्यायः हरिः ॐ मां वयगुं सोमवृते तव मनस्तनूभिभृतः प्रजावन्तः सचेमहि एकतेरुद्रभागः सहस्रसाम्बिकया तञ्जुकसुपाहैकते रुद्रभाग आकुस्ते पशुः अवर्द्रमदी महजवदेवं त्र्यम्बकं मा यथा नो वशसस्करद्यथा नः श्रेयसस्करद्यथा नो व्यवसाय जात भेकजमसि भेकजङ्गवे स्वाय मुरुगाय भेकजं मा सुखं मेकाय मेध्यै त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनं मा उर्वारुकमिव वन्दनान् मृत्योर्मुखीयमामृतात् त्र्यम्बकं जजामहे सुगन्धिं पतिवेदनं मा उर्वारुकमिव वन्दनादितो मुखीयमामुतः एतते रुद्रावसन्तेन परो मूजवतोतीः अवतत सन्वापि नागावसः कृतिवासाहिगुं गन्नः शिवोतीः त्रायुखं च मदग्नेः कश्यपश्च त्रायुखं मा यद्देवे कुत्रायुखं तन्नो असुत्रायुखं मा
शिवो नापासि स्वदिति सेविता नमते अस्तु मामाहि गुंसेः निवर्तयाम्यायुगे नाद्याय प्रजननाय राय शोकाय सुप्रजात्वाय सुवीर्याय। अथ सप्तमोऽध्यायः। हरिः ओम् उग्रश्च भीमश्च ध्वान्तश्च धुनिश्च साश्वाश्चाभिगुवाच विक्षिपः स्वाहा अग्निगुं हृदयेन सनिगुं हृदयाग्नेण पशुपतिं कृष्णहृदयेन भवन् जघ्ना सर्वं मतस्नाभ्यामीदानं मन्युना महादेवमन्तः प्रसपेनो ग्रन्देवं मनिषुना वसिषानु सिंहीलिकोशाभ्यां मा उग्रलोहितेन मित्रगुं सौवृतेन दुरन्दौ मृतेनेन्दं प्रवीरेण मरुतो बलेन साध्यान् प्रमुदा भवस्य कण्ठगुं रुद्रस्यान्तः पाशव्यं महादेवस्य चक्रचर्वस्य वनिषुः पशुपतेः पुरी तथा लोमभ्यः स्वाहा लोमभ्यः स्वाहा त्वचे स्वाहा त्वचे स्वाहा लोहिताय स्वाहा लोहिताय स्वाहा मेदोभ्यः स्वाहा मेदोभ्यः स्वाहा मागुंसेभ्यः स्वाहा मागुंसेभ्यः स्वाहा स्नावभ्यः स्वाहा स्नावभ्यः स्वाहाभ्यः स्वाहा तभ्यः स्वाहाभ्यः स्वाहाभ्यः स्वाहा रेतसे स्वाहा पायवे स्वाहा आयासाय स्वाहा प्रायासाय स्वाहा संन्यासाय स्वाहा व्यासाय स्वाहोध्यासाय स्वाहा शुचे स्वाहा शोचते स्वाहा शोचमानाय स्वाहा शोकाय स्वाहा तपसे स्वाहा तपते स्वाहा तप्यमानाय स्वाहा तप्ताय स्वाहा धर्माय स्वाहा निकृते स्वाहा प्रायश्चित्ते स्वाहा भेदजाय स्वाहा जमाय स्वाहा अन्धकाय स्वाहा मृतवे स्वाहा ब्रह्मणे स्वाहा ब्रह्मत्याये स्वाहा ऋषिभ्यो देवेभ्यः स्वाहा द्यावा पृथिवीभ्यः स्वाहा। अथ अष्टमोऽध्यायः। हरिः ॐ वाजशमे प्रसवशमे प्रयतिशमे प्रसितिशमे दीतिशमे क्रतुशमे स्वरशमे श्लोकशमे श्रवशमे श्रुतिशमे ज्योतिषमे सुशमे दुर्गेण कल्पन्तां वा बाणशमे पानशमे व्यानशमे सुशमे चितञ्चम आधीतञ्चमे वाक्षमे मनशमे चतुषमे श्रोत्रञ्चमे चतुषमे बलञ्चमे जिह्नेन कल्पन्तां वा ओजशमे सर्षम आत्मा च मे तनुषमे सर्म च मे वर्म च मेऽङ्गानि च मे स्थीनि च मे भरोगुङ्गि च मे शरीराणि च आयुषमे जरा च मे जिह्नेन कल्पन्तां वा एषञ्चम आधिपत्यञ्च मे मन्विषमे भामशमे वशमे मशमे जेमा च मे महिमा च मे भरिमा च मे प्रतिमा च मे प्रतिमा च मे प्राग्मा च मे मृदञ्च मे मृतिशमे दुर्गेण कल्पन्तां मा सत्यञ्च मे श्रता च मे जग च मे धनञ्च मे विधञ्च मे मा च मे क्रीडा च मे मोदश मे जातञ्च मे जनिकवाणिञ्च मे सुखञ्च मे सुकृतञ्च मे दुर्गेण कल्पन्तां मा विदञ्च मे मृदञ्च मे यमञ्च मे नामयश मे जीवादृश मे दीर्घायुतञ्च मे नमितञ्च मे भयञ्च मे सुखञ्च मे शयनञ्च मे सुभाष मे सुधिरञ्च मे दुर्गेण कल्पन्तां मा यन्ता च मे धर्ता च मे क्षेमश्च मे निश्च मे विध्वञ्च मे वास मे संविच मे व्यातरञ्च मे सूच मे प्रसूच मे श्रीरञ्च मे लयश मे दुर्गेण कल्पन्तां मा सञ्च मे वयश्च मे प्रियञ्च मे नुकामश्च मे कामश मे सौमनश्च मे भगश मे द्रविणञ्च मे भरञ्च मे श्रेयश मे वसीयश मे जसश मे दुर्गेण कल्पन्तां मा ऊर्कच मे सूनिता च मे पयश मे रसश मे घृतञ्च मे मधुच मे सखि च मे सपीदिश मे टुकिश मे पिश मे जैत्रञ्च महोदिभिजञ्च मे जिज्ञेन कल्पन्तां मा रयश मे रायश मे पृषञ्च मे पृष मे पिबुच मे प्रभुच मे पूर्णञ्च मे पूर्णतरञ्च मे कुयवञ्च मे चिदञ्च मे नञ्च मे शुच मे जिज्ञेन कल्पन्तां मा पितञ्च मे वेद्यञ्च मे भूतञ्च मे भैक्ष मे सुखञ्च मे सुरथञ्च मरिधञ्च मरिदिश मे कृतञ्च मे कृतिश मे मतिश मे सुमतिश मे जिज्ञेन कल्पन्तां मा प्रियश मे जवाश मे माकाश मे तुलाश मे मृदगाश मे खल्वाश मे प्रियङ्गाश मे रवश मे श्यामाकाश मे दीवाराश मे गोधूमाश मे मसूराश मे दृगेण कल्पन्तां मा अस्माच मे मृत्तिकाश मे गृहश मे पर्वताश मे शिखराश मे वनस्पतयश्च मे हिरण्यञ्च मे यश मे श्यामञ्च मे लोहञ्च मे सीतञ्च मे क्रभुश मे दृग्नेन कल्पन्तां मा अग्निशम आपश मे वीरुदशम ओकदश मे कृष्णपचाश मे कृष्णपचाश मे ग्राम्याश मे बसव आरण्याश मे वितञ्च मे वितिश मे भूतञ्च मे भूतिश मे जिनेन कल्पन्तां मा वसुच मे वसति च मे कर्म च मे सतिश मे अपश मे हेमश मे याच मे गतिश मे जिनेन कल्पन्तां मा
अग्निशम इंद्र च मे सोम चम इंद्र च मे सविता चम इंद्र च मे सरस्वती चम इंद्र च मे पूगा चम इंद्र च मे बृहस्पति चम इंद्र च मे जिगेन्द्रवन्ताम् इंद्र चम इंद्र च मे वरुण चम इंद्र च मे दाता चम इंद्र च मे दुष्टा चम इंद्र च मे मरुत चम इंद्र च मे श्री च मे देवा इंद्र च मे जिगेन्द्रवन्ताम् पृथिवी चम इंद्र च मे दर्शन चम इंद्र च मे ज्योति चम इंद्र च मे समा चम इंद्र च मे नक्षत्राणि चम इंद्र च मे दिश चम इंद्र च मे जिगेन्द्रवन्ताम् अगुंसु च मे रश्मि च मे दाभ्य च मे दिपति च मौभागुंसु च मे दधाग च मैन्द्रवाय च मे मैत्रावरुण च महाश्विन च मे प्रतिवृतान च मे शुक्र च मे मन्दी च मे जिगेन्द्रवन्ताम् आग्रेण च मे वैश्वदेव च मे ध्रुव च मे वैश्वानर च मन्द्राग्न च मे महावैश्वदेव च मे भरतीया च मे निदेवल्य च मे सावित्र च मे सारस्वत च मे वाग्नीवत च मे हारियोजन च मे जिगेन्द्रवन्ताम् तृचश्च मे तमसाश्च मे वायव्यानि च मे द्रोणकलश्च मे द्रावाणश्च मे निगमणे च मे भूतश्च आधवनीय च मे वेद च मे वरश्च मे वृदश्च मे त्वराकारश्च मे जिगेन्द्रवन्ताम् अग्निश्च मे धर्मश्च मे रक्ष मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दिदिश मे दिदिश मे दोश्च मे कुलयः स्वलयोदिश्च मे जिगेन्द्रवन्ताम् वृदं च मृतवश्च मे तपश्च मे संवत्सरश्च मे घोरात्रे ऊर्वशी वे बृहद्रथन्तरे च मे जिगेन्द्रवन्ताम् एका च मे त्रिषश्च मे त्रिषश्च मे पञ्च च मे पञ्च च मे सप्त च मे सप्त च मे नव च मे नव च एकादश च एकादश च मे त्रयोदश च मे त्रयोदश च मे पञ्चदश च मे पञ्चदश च मे सप्तदश च मे सप्तदश च मे नवदश च मे नवदश च एकविभुङ्गति च एकविभुङ्गति च मे त्रयोविभुङ्गति च मे त्रयोविभुङ्गति च मे पञ्चविभुङ्गति च मे पञ्चविभुङ्गति च मे सप्तविभुङ्गति च मे सप्तविभुङ्गति च मे नवविभुङ्गति च मे नवविभुङ्गति च एकत्रिभुङ्गति च एकत्रिभुङ्गति च मे त्रयत्रिभुङ्गति च मे जिगेन्द्रवन्ताम् चतस्रश्च मे ष्टौ च मे ष्टौ च मे द्वादश च मे द्वादश च मे षोडश च मे षोडश च मे विभुङ्गति च मे विभुङ्गति च मे चतुर्विभुङ्गति च मे चतुर्विभुङ्गति च मे अष्टाविभुङ्गति च मे अष्टाविभुङ्गति च मे द्वात्रिभुङ्गति च मे द्वात्रिभुङ्गति च मे षट्त्रिभुङ्गति च मे षट्त्रिभुङ्गति च मे चत्वारिभुङ्गति च मे चत्वारिभुङ्गति च मे चतुर्वारिभुङ्गति च मे चतुर्वारिभुङ्गति च मे अष्टाचत्वारिभुङ्गति च मे जिगेन्द्रवन्ताम् त्रयोविश्च मे त्रयोभिः च मे द्वितीयवाच्य मे द्वितीयोभिः च मे पञ्चाविश मे पञ्चाभिः च मे त्रिवर्ष मे त्रिवर्षा च मे त्रिजवाच्य मे त्रिजोभिः च मे जिगेन्द्रवन्ताम् पशवाच मे पशौहि च मक्षा च मे वसा च मरिभवश्च मे मेहश मे नवाश मे धेनुश मे जिगेन्द्रवन्ताम् वाजाय स्वाहा प्रसवाय स्वाहा पिराय स्वाहा कृतवे स्वाहा प्रसवे स्वाहा हृदये स्वाहाय मुग्धाय स्वाहा मुग्धाय वैनगुंसिनाय स्वाहा विनगुंसिनान्त्यायनाय स्वाहान्त्याय भुवनाय स्वाहा भुवनसपतये स्वाहाधिपतये स्वाहा प्रजापतये स्वाहायन्ते वित्ताय जन्तासि जमन ऊचे त्वा मृते त्वा प्रजानान्त्वाधिपत्याय आयुर्जस्नेन कल्पताम् स्वदेवा अगन्मामृता अभूम प्रजापतेः प्रजा अभूम वे स्वाहा हरिः ॐ मारीचं वाचं प्रपदे मनोजजुः प्रपदे साम प्राणं प्रपदे चक्षुः श्रोत्रं प्रपदे वागोजः सहजो मयि प्राणापानौ जनेशिदं चक्षुर्मनसो वातितृणं बृहस्पतिर्मे तथातु सन्नो भवति भुवन सरस्वतिः भूर्भुवः स्वाहा गायत्री मंत्र स्वयं बोले काया नचित्रा आभूवसूते सदा वृदः सखा कया सचिष्टया वृता कस्त्वा सत्यो मदा नामकं विशो मतदन्धसः दृढाधियार्यवसु अभिगुणः सखीनामविता चरित्रीणां मा सतं भवा स्युतिभिः कया त्वन्यभूत्याभिप्रबन्धसे प्रखन्ना कया स्तोत्रभ्याभर इन्द्रो विश्वसराजति सन्नो वसतिपदे सञ्चतुपदे
सन्नो विग्रह संवरुण सन्नो भवतु जम सन्न इंद्रो बृहस्पति सन्नो विष्णुक्रम सन्नो वातः पवता सूर्य सन्न गणिकृतदेव पर्जन्यो अभिवर्गतु अहानिसंभवन्तु नः शगुं रात्रिः प्रतिधीयताम् सन्न इन्द्राग्नि भवता महोभिः सन्न इन्द्रा वरुणा रातव्या सन्न इन्द्रा पूकणा वाजसातौ सविन्द्रा सोमा सुविताय संयोः सन्नो देवी रविषयः वो भवन्तु वीतये सन्नो रविश्रवन्तु नः शौनाम् पृथिवीनो भवान् क्षरानि मेसनि यतच्छानः सर्वसप्रथाः आपो हिषामयो गोस्थानम् पूज्ये दधातन महेरणाय चक्षसे जोगः दिवतमो रसस्य भाजयते हनः उषतीरिव मातरः तस्मा अरङ्गमामवोचस्याय जिन्वत आपो जनयथाचनः द्यौः शान्तिरन्तरिक्षपुं शान्तिः पृथिवी शान्तिरापः शान्तिलोकदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेति दृते दृग्हामि तृशमा चक्षुपाद्रवाणि भूतानि समीक्षन्ताम् मा मित्रशहं चक्षुपाद्रवाणि भूतानि समीक्षे मित्रश चक्षुका समीक्षामहे द्रिते द्रिगुंहमा ज्योक्ते सन्दृशि जीव्या संयोक्ते सन्दृशि जीव्या सम्मा नमस्ते हर्षे शोचिके नमस्ते अशोचिके अन्यास्ते अस्मत्तपन्तु हेतयः पावको सव्यगुंजीवो भव नमस्ते अस्विदुते नमस्ते स्तनैतवे नमस्ते भगवन्नस्यतः स्वः समीहसे जतो यतः समीहसे ततो नो अभयं कुरु सन्नः गुरुप्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियाण आप ऊपदयः सन्तु दुर्मित्रिया तस्मै सन्तु ज्योष्मान् द्वेषिजन् च वयन्ति कुमः तच्चक्षुरेव हितम् पुरस्ताच्छुप्रमुचरत पशेम शरदः सतम् जीवेम शरदः शतघ्नम् शृणुयाम शरदः शतम् प्रभ्रवाम शरदः शतमदीनाः श्याम शरदः शतम् भूयिष शरदः सदा हरिः ॐ मा स्वस्ति न इन्द्र वृषद्रवाः स्वस्ति नः भूपा विश्ववेदाः स्वस्ति न सारथ्यो अरिष्टमेभिः स्वस्ति नो बृहस्पति दधातु पयः पृथिव्याम् पयोकदेहुपयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु मह्यम् मा विष्णोरलाटमसि विष्णोः सत्येष्ठो विष्णोः शिवरसि विष्णो ध्रुवोऽसि वैष्णवमसि विष्णवे त्वा अग्निर्देवता पातो देवता सूर्यो देवता चन्द्रमा देवता वरवो देवता रुद्रा देवता द्वितीया देवता मरुतो देवता श्रीदेवा देवता बृहस्पतिदेवतेन्द्रो देवता वरुणो देवता सद्यो जातम् प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवे नादि भवे भवस्य मां भवो भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः बलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्योऽघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानाम् ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवौं मे अस्तु सदा शिवौं मा शिवो नामा शिवरिति सेविता नमस्ते अस्तु मामाहि पुंसीः निवर्तयाम्या युगे नाद्याय प्रजननाय राय शोभाय सुप्रजास्त्वाय सुवीर्याय विश्वानि देव समित दुरितानि परासुव जद्भद्रं तन्न आसुव द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोगदयः शान्तिः वदवदयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्ति
अभिवेधि ओम सर्वे काम वाये कवेदाना गुरसो यत्साम सर्वे कामे वैनमे तद्वेदाना गुरसे नाभिगिंचति ओम शांति ही शांति ही शांति ही सुशांति भवतु श्री सदा शिवार्पणमस्तु।